योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन च अद्य पुनरेकवारमस्माभिः परमपावनेऽस्मिन् आश्विनमासे शुक्लपक्षे द्वितीयायां सोमवासरे एतदनुसारम् अक्टोबर् मासस्य 16 दिनाङ्के त्रयोविंशति-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवद्विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं वयं सद्ग्रन्थं सेवयामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। ब्रह्मणः स्वरूपं किमस्ति, ब्रह्मणः परिचयः कः इति विविधैः विशेषणैः भगवत्पादाः निरूपयन्ति। किं नाम ब्रह्म, किं ब्रह्म तत्त्वं, किं च तस्य स्वरूपम् इत्यस्मिन् सन्दर्भे चर्चा चलति। द्वाभ्यां श्लोकाभ्यां वा द्वयोः श्लोकयोः ब्रह्मतत्त्वस्य बहूनि विशेषणानि प्रदत्तानि सन्ति। येषु विशेषणेषु कानिचन विशेषणानि अस्माभिः विलोकितानि। एकैकस्य विशेषणस्य अस्माभिः बहु गभीरं चिन्तनं कर्तव्यमस्ति चेदेव एतस्य परिचयः भवति। पुनश्च यावत् परिचयः न भवति तावत् प्रीतिः न भवति। संस्कृतभाषायाः एकः सिद्धान्तः अस्ति, परिचयेन विना प्रीतिर्न भवति। परब्रह्मणः परिचयः प्राप्तव्यः अस्ति चेत् शब्दब्रह्मणः परिचयः आवश्यकः अस्ति। शब्दब्रह्मणः परिचयं विना परब्रह्मणः परिचयः भवितुं नार्हति। अतः शाब्दे परे च निष्णातः इति एकं विशेषणं प्रदत्तं वर्तते गुरोः श्रीमद्भागवत महापुराणे। शब्दब्रह्मणि अपि यः निष्णातः अस्ति एवं च परब्रह्मणि अपि यः निष्णातः अस्ति तादृशः कश्चित् समर्थः गुरुः भवति चेदेव सः परब्रह्मणः परिचयं कारयितुं शक्नोति। तर्हि शब्दब्रह्मणः परिचयेन परब्रह्मणः परिचयः भवति इति कृत्वा अत्र विविधानि विशेषणानि प्रदत्तानि सन्ति। परिचयेन विना प्रीतिर्न भवति। यदि प्रीतिः अस्ति, परब्रह्मणि यदि प्रीतिः अस्ति चेत् तस्य एकः अर्थः भवति शब्दब्रह्मणः परिचयः अस्ति। यदा परिचयः भवति तदानीमेव प्रीतिः भवति। यावत् परिचयः नास्ति तावत् प्रीतिः नास्ति।
तर्हि अत्र द्वयोः श्लोकयोः यानि विशेषणानि प्रदत्तानि सन्ति तेषां विशेषणानां तयोः श्लोकयोः पुनरेकवारम् अनुसन्धानं कृत्वा यानि विशेषणानि अस्माभिः यथामति दृष्टानि ज्ञातानि श्रुतानि सन्ति तेषाम् एकवारम् आवृत्तिं कृत्वा पुनः अग्रे अनुसरामः। अतः परं ब्रह्म सदद्वितीयं विशुद्धविज्ञानघनं निरञ्जनं प्रशान्तमाद्यन्तविहीनमक्रियं निरन्तरानन्दरसस्वरूपं निरस्तमायाकृतसर्वभेदं नित्यं सुखं निष्कलमप्रमेयम् अरूपमव्यक्तमनाख्यमव्ययं ज्योतिः स्वयं किञ्चिदिदं चकास्ति। द्वाभ्यां श्लोकाभ्याम् अस्माभिः तद्ज्ञेयमस्ति यद् ब्रह्मणः स्वरूपं किम् अस्ति। तर्हि अत्र अस्माभिः ज्ञातं यत् परं सत् अद्वितीयं विशुद्धं विज्ञानघनं निरञ्जनम् इति षड्विशेषणानि ज्ञातानि। एकैकस्मिन् विशेषणे अस्माभिः विशेषतः ध्यानं दत्त्वा चिन्तनं कृत्वा निदिध्यासनं यावद् यात्रा क्रियते चेदेव ब्रह्मतत्त्वं ज्ञातुं प्रभवामः, नान्यथा अयं वाग्व्यापारः एव अस्ति इति अस्माभिः अवगन्तव्यम्। तर्हि निर्गतम् अत्र एकोऽपि दोषः तादृशः नास्ति यः दोषः यस्मिन् विद्यते इति कृत्वा उक्तं वर्तते। अत्र एकमपि दूषणं नास्ति, मालिन्यं नास्ति, कलङ्कः नास्ति, दोषः नास्ति, तादृशः अयमेकः शब्दः अस्ति निरञ्जनः। एतानि सर्वाण्यपि विशेषणानि सन्ति। विशेषणस्य अर्थः भवति यः शब्दः त्रिषु लिङ्गेषु चलति तद् विशेषणं भवति। अतः पुल्लिङ्गे भवति निरञ्जनः, स्त्रीलिङ्गे भवति निरञ्जना, नपुंसकलिङ्गे भवति निरञ्जनम्। सर्वेषामपि शब्दानाम् अत्र परब्रह्मणः विशेषणं येषु शब्देषु गुम्फितमस्ति ते सर्वेपि शब्दाः विशेषणभूताः सन्ति, अर्थात् त्रिषु लिङ्गेषु एते शब्दाः चलन्ति। अतः ब्रह्मतत्त्वस्य चर्चा क्रियते इति कृत्वा सर्वेपि नपुंसकलिङ्गे शब्दाः भविष्यन्ति। किन्तु एतादृशः ईश्वरः अस्ति, एतादृशः विभुः अस्ति, एतादृशः परमात्मा अस्ति इति यदि अस्माभिः प्रतिपादनीयमस्ति चेत् सर्वेपि शब्दाः पुनः पुल्लिङ्गे भविष्यन्ति। परः, सतः, अद्वितीयः, विशुद्धः, विज्ञानघनः, निरञ्जनः एते सर्वेपि पुल्लिङ्गवाच्याः शब्दाः भविष्यन्ति। कारणं विशेष्यं यदि पुल्लिङ्गे अस्ति चेत् विशेषणानि पुल्लिङ्गे भवन्ति, विशेष्यं यदि नपुंसकलिङ्गे अस्ति चेत् विशेषणानि नपुंसकलिङ्गे भवन्ति। तर्हि अत्र सर्वाण्यपि विशेषणानि नपुंसकलिङ्गे एतस्मात् कारणात् सन्ति, कारणमत्र विशेष्यं नपुंसकलिङ्गे वर्तते। ब्रह्म इति नपुंसकलिङ्गे शब्दः अस्ति इति कृत्वा तस्य विशेषणानि अपि सर्वाण्यपि नपुंसकलिङ्गे सन्ति। यल्लिङ्गं यद्वचनं या च विभक्तिर्विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिर्विशेषणस्यापि इति प्रसिद्धः अयमेकः सिद्धान्तः वर्तते। इतः परमग्रे परब्रह्मणः विशेषणं किमस्ति, वैशिष्ट्यं किमस्ति? तर्हि अत्र उक्तं प्रशान्तम्, अत्यन्तं शान्तिमयं तत्त्वम् अस्ति इति प्रशान्तम्। शान्त शब्दस्य अर्थः भवति अयं शान्तः अस्ति, इदं शान्तम् अस्ति इति तदानीं वक्तुं शक्यते यदा कदाचित् क्रुद्धः भवति, पुनः इदानीं सः शान्त्या उपविष्टः अस्ति चेत् शान्तः अस्ति। किन्तु कदापि क्रुद्धः न भवति इति प्रशान्तः इति एकः भेदः दर्शितः वर्तते। शान्तप्रशान्तयोः कः भेदः? कः शान्तः अस्ति, कः प्रशान्तः अस्ति? कदाचित् क्रुध्यति, किन्तु इदानीं सौम्यभावेन उपविष्टः अस्ति चेत् सः शान्तः अस्ति। किन्तु क्रोध कर्तुं न जानाति, कया रीत्या क्रोधः कर्तव्यः एतदपि ज्ञानं यस्मिन् नास्ति सः प्रशान्तः अस्ति। श्रीमद्भागवत महापुराणे इदमेकं विशेषणं वर्तते सप्तमस्कन्धे प्रह्लादस्य। भक्तप्रवरः अस्ति प्रह्लादः। सः प्रह्लादः विविधान् अत्याचारान् सोढ्वापि प्रशान्ततया उपविष्टः वर्तते। हिरण्यकशिपुः प्रताडयति, भर्त्सयति, तथापि अयं प्रह्लादः कदापि क्रुद्धः न भवति।
सौम्यदशायामेव तिष्ठति इति कृत्वा अयं प्रह्लादः प्रशान्तः अस्ति इति तत्र उक्तं वर्तते। भवतु शान्तशब्दस्याग्रे प्र उपसर्गः अस्ति, तेन प्रशान्तशब्दः भवति, किन्तु एकेन उपसर्गेण अपि अर्थभेदः भवति, महान् अर्थभेदः भवति। उपसर्गाणाम् इदं महत्त्वम् अस्ति। अतः शान्तप्रशान्तयोः कः भेदः इति कश्चित् सामान्यजनः यदि उत्तरति चेद् वदति अत्र प्र उपसर्गः अस्ति, अन्यत् किमपि नास्ति, शान्तशब्दस्तथैव अस्ति, किन्तु अर्थे महान् भेदः अस्ति। कदापि क्रोधः न येन ज्ञातः, कया रीत्या क्रोधः कर्तव्यः, कया रीत्या क्रोधः भवति, कदापि क्रुद्धः न भवति। तादृशः यदि कश्चित् जीवः, तादृशः कश्चित् जनः यदि अस्ति चेत् सः प्रशान्तः अस्ति। एवञ्च प्रशान्तभावः कदा आगच्छति तर्हि श्रीमद्भागवत महापुराणे एव उक्तं वर्तते। दशमस्कन्धे यदा कृष्णसुदाम्नोः मेलनं भवति तस्मिन् समये सान्दीपनीं गुरुं स्मृत्वा श्रीकृष्णः सुदाम्ने कथयति, गुरोरनुग्रहेणैव पुमान् पूर्णः प्रशान्तये। मनुष्यः पूर्णः भवति, मनुष्यः प्रशान्तः भवति यदा गुरोः पूर्णः अनुग्रहः भवति। पूर्णरूपेण यदा कश्चित् समर्थः गुरुः अनुग्रहं करोति, कृपां वर्षति, तदानीं जीवः, मनुष्यः, साधकः, भक्तः, शिष्यः, छात्रः पूर्णः भवति, प्रशान्तः भवति। इदं विशेषणद्वयं वर्तते। गुरोः कृपायाः किं फलं तद् यदि ज्ञेयमस्ति चेत् तदानीं ज्ञातुं शक्यते। यदि शिष्ये, साधके, भक्ते परिपूर्णता अस्ति चेदपि परिपूर्णतायाः कारणमस्ति अनुग्रहः। एवं च प्रशान्तत्वमस्ति चेदपि तस्य कारणमस्ति गुरोः अनुग्रहः। स्वयं भगवान् वदति, गुरोरनुग्रहेणैव पुमान् पूर्णः प्रशान्तये। तर्हि न कदाचिदपि परब्रह्म तत्त्वमपि तादृशं वर्तते यः कदापि यत् तत्त्वं कदापि न क्रुध्यति। कदाचित् प्रश्नः भवति, जिज्ञासायां प्रश्नः भवति, प्रह्लादस्य उद्धारं कर्तुं, समाधानं कर्तुं स्तम्भात् यः नृसिंहः प्रकटितः तद् ब्रह्मतत्त्वमेव अस्ति, तर्हि स्तम्भात् प्रकटितं तत् तत्त्वं तु क्रोधमयमस्ति, तत्र तु क्रोधः अस्ति, भगवान् नृसिंहः। प्रश्नः भवति, तर्हि तत्र तादृशं नास्ति। किमर्थम्? एतस्य समाधानं बहु उत्तमम् अस्ति, अस्माभिः सावधानेन श्रोतव्यं भवति। भगवान् नृसिंहः एकं शरीरं धृत्वा नागच्छति, द्वाभ्यां शरीराभ्याम् आगच्छति। पूर्वभागः अस्ति सिंहस्य, उत्तरभागः अस्ति शरीरस्य मनुष्यस्य। तर्हि पूर्वभागः सिंहस्य अस्ति, सिंहस्य स्वभावः क्रोधमयः अस्ति इति कृत्वा सिंहस्य या प्रकृतिः अस्ति तां प्रकृतिं परिरक्षितुं तत्र क्रोधः अनिवार्यरूपेण अस्ति। तत्र यद् ब्रह्मतत्त्वम् अस्ति तद् ब्रह्मतत्त्वं न क्रुध्यति, तत्र क्रोधः नास्ति। सिंहस्य स्वभावः अस्ति, अतः तस्य सिंहस्य प्रभावः अस्माभिः दर्शनीयः अस्ति। चेदेव सिंहः सिंहः लगति, नान्यथा सिंहे सिंहत्वं न स्यात्। अतः भगवता यत् स्वरूपं धृतं तत्र क्रोधः दर्शितः, किन्तु केन अंगेन? उत्तमांगेन, मस्तिष्केन, मस्तकेन क्रोधः प्रकटितः भवति। तर्हि तदानीं ज्ञानं भवति, ओ अत्र तु सिंहः अस्ति इति कृत्वा सिंहेन स्वप्रकृतिः दर्शिता, स्वप्रकृतिः दर्शिता। अतः तया प्रकृत्या एव इदं भवति, तया प्रकृत्या इदं भवति। अतः अत्र प्रोक्तं परं ब्रह्म तत्त्वं तु अस्ति, परमं शान्तं तत्त्वम् अस्ति, प्रशान्तं तत्त्वम् अस्ति, कदापि तत्र क्रोधः नास्ति। अतः भगवान् अपि न क्रुध्यति। कारणं भगवान् भक्तवत्सलः इति एकं विशेषणं प्रदत्तं वर्तते। भगवान् भक्तवत्सलः अस्ति, अतः अत्र उक्तं वर्तते यत् एतद् लक्षणं वर्तते परब्रह्मणः। इदं विशेषणमस्ति परब्रह्मणः। अत्र प्रशान्तम् इति एकं विशेषणमस्ति, अत्यन्तं शान्तिमयं
एकोऽपि विक्षेपः नास्ति आत्मनि मनसः यत्तत्त्वं परे अस्ति बुद्ध्याः यत्तत्त्वं परे अस्ति तादृशं तत्त्वमस्ति यत्र विचाराणामपि प्रवाहः न प्रवहति विचारशून्यत्वम् आगच्छति मनुष्यः यथा यथा शास्त्रं शृणोति तथा तथा उत्तमाः विचाराः आगच्छन्ति किन्तु तत् शास्त्रं यदा परिपक्वं भवति तदानीं शनैः शनैः पुनः विचाराणां न्यूनता आगच्छति पुनरेकवारं श्रोतव्यं ध्यानेन मनुष्यः यावत् कालपर्यन्तं विचारयति यदहं बुद्धिमान् अस्मि बुद्धिमान् इत्यस्य किं लक्षणम् उत्तमानां विचाराणां संग्रहः यत्र अधिकतया अस्ति सः बुद्धिमान् अस्ति शास्त्राणि पठित्वा शास्त्राणि श्रुत्वा यत्र उत्तमाः विचाराः स्थिराः भवन्ति अर्थात् अधमानां विचाराणां यत्र स्थानमेव नास्ति अधम विचाराः यत्र न सन्ति स बुद्धिमान् उत्तमाः विचाराः यत्र सन्ति स बुद्धिमान् उत्तमाः विचाराः कया रीत्या आगच्छन्ति उत्तमानां विचाराणां कया रीत्या सर्जनं भवति तर्हि अत्र प्रोक्तं वर्तते शास्त्राणि पठित्वा शास्त्राणि श्रुत्वा चिन्तनयात्रां कृत्वा निदिध्यासनं यावत् गन्तव्यमस्ति चेदेव विचाराणां शनैः शनैः अभिवृद्धिः भवति उत्तमानां विचाराणाम् अभिवृद्धिः भवति सत्यं किन्तु शास्त्रेषु एकस्याः दशायाः अपि वर्णनं विहितं वर्तते सा दशा अस्ति निर्विचारात्मिका दशा निर्विचारात्मिका स्थितिः निर्विचारात्मिका अवस्था कदा आगच्छति यदा मनुष्यः अधिकाधिकाम् अनुभूतिं करोति पश्चात् विचाराणां संख्या न्यूना भवति अस्माभिः गणना न क्रियते कदाचित् गणना क्रियते चेत् सा गणना उत्तमा अस्ति योग्या अस्ति सत्या अस्ति इति वक्तुमपि न शक्यते का गणना सा तर्हि प्रातः उत्थाय रात्रिं यावत् आदिनम् अस्माभिः कति विचाराः कृताः तेषां विचाराणां संख्या तस्याः संख्यायाः यदि पूर्णतया परिगणना क्रियते चेत् आश्चर्यताम् आगमिष्यति आश्चर्यं प्राप्स्यामः ओ एतावन्तः विचाराः आदिनं चलन्ति मस्तिष्के का आवश्यकता किं प्रयोजनम् एतैः विचारैः मम किं कल्याणम् किन्तु बुद्धिः कार्यान्विता अस्ति इति कृत्वा सततम् एकस्मात् विषयात् द्वितीयं विषयं द्वितीयस्मात् विषयात् तृतीयं विषयं क्रमेण चलति इदं चक्रम् किन्तु यः साधकः अस्ति यः भक्तः अस्ति यः छात्रः अस्ति यः शास्त्रोपासकः अस्ति सः किं करोति शनैः शनैः एतेषां विचाराणां न्यूनता भवेत् तदर्थं यत्नशीलः भवति तर्हि प्रश्नः भवति निर्विचारात्मिका स्थितिः कया रीत्या आगच्छति तदर्थं किं कर्तव्यम् तर्हि एकस्मिन् विषये एकस्मिन् विचारे एकस्मिन् उत्तमविचारे अधिककालं यावत् तत्र स्थेयम् अस्ति अग्रे यात्रां कर्तुम् उद्युक्ता तत्र न दर्शनीया चेत् इदं भवितुमर्हति नान्यथा न निर्विचारात्मिका स्थितिः इयं दशा वर्तते इयम् अवस्था अस्ति साधकस्य एका अवस्था अस्ति अस्माभिः विचारः कर्तव्यः भवतु अहं शास्त्रस्यैव विविधान् विचारान् करोमि किन्तु तत्र विचाराणां यदि संख्या प्राबल्यम् अस्ति संख्या बाहुल्यम् अस्ति चेत् चिन्तायाः विषयः कः तर्हि चिन्तायाः विषयः सः अस्ति यदहं चिन्तनम् अधिकं करोमि किन्तु निदिध्यासनं प्रति न गच्छामि यदि निदिध्यासनं प्रति गच्छामि चेत् विचाराणां संख्या न्यूना भवति नान्यथा न भवति कस्मिंश्चित् एकस्मिन् विचारे अस्माभिः स्थिरता प्राप्तव्या वर्तते कः विचारः मया दीर्घकालं यावत् कृतः यः विचारः दीर्घकालं यावत् चलति तेन कारणेन विचाराणां संख्या न्यूना भवति अस्माभिः एकः विचारः पूर्णः न कृतः तावत्तु द्वितीयः विचारः आगच्छति यथा समुद्रे एकं तरङ्गं तटं न प्राप्नोति
वा एकः तरङ्गः तटं न प्राप्नोति तावत्तु द्वितीयः तरङ्गः आगच्छति। तद्वत् समुद्रे यथा तरङ्गाः सन्ति तद्वदेतस्मिन् शरीरे मस्तिष्के बुद्ध्यां बुद्धौ वा तरङ्गाः अर्थात् विचाराः सन्ति। एकस्य दुःखस्य न यावदन्तो गच्छाम्यहं पारमिवार्णवस्य तावद्द्वितीयं समुपस्थितं मे छिद्रेष्वनर्था बहुली भवन्ति इति एकं पद्यं वर्तते। तर्हि अत्र विचाराणां तरङ्गाः नैरन्तर्येण चलन्ति। एतद् मास्तु शास्त्राणि श्रुत्वा श्रुत्वा शास्त्राणि पठित्वा पठित्वा शास्त्राणां चिन्तनं कृत्वा कृत्वा अत्र अस्माभिः विचारः कर्तव्यः। कः विचारः कर्तव्यः? एतत् न भवेत् तदर्थं मया काचित् यात्रा कर्तव्या अस्ति। सा यात्रा का वर्तते? संस्कृत भाषायाम् अणुमुल् इति एकः प्रत्ययः अस्ति। अणुमुल् पूर्वं कदाचित् एतस्मिन् विषये वार्ता न जाता इति कृत्वा किञ्चित् परिचयम् ईषत् परिचयं कारयित्वा अग्रे गच्छामि। सम्बन्धभूतकृदन्तं वर्तते। तत्र किं भवति? कृत्वा कृत्वा दृष्ट्वा दृष्ट्वा स्मृत्वा स्मृत्वा एवं प्रकारेण वारद्वयं यदा एका क्रिया अस्माभिः वर्ण्यते प्रतिपाद्यते तत्र परिवर्तनं कृत्वा यत् स्वरूपम् आगच्छति तद् अणुमूल रूपेण उच्यते। अणुमूल अर्थात् किम्? तर्हि स्मृत्वा स्मृत्वा इति यदि वारद्वयम् उच्यते स्मृत्वा स्मृत्वा तर्हि तत्र भवति स्मारं स्मारं, दृष्ट्वा दृष्ट्वा दर्शं दर्शं, कृत्वा कृत्वा कारं कारं, नत्वा नत्वा नामं नामम्। एवं प्रकारेण यत् स्वरूपम् आगच्छति तत् सम्बन्धभूतकृदन्तस्य अपरं रूपम् अणुमूल इति अस्ति। तर्हि अत्र तथैव प्रोक्तं वर्तते यद् विचाराणां या संख्या वर्तते सा संख्या प्रतिदिनं यदि न्यूना भवति चेदेव अस्माभिः विचारः कर्तव्यः। अहं योग्यां दिशि अस्मि। तर्हि अत्र एतदेव प्रोक्तं वर्तते यत् मनुष्यः मनसः या अवस्था वर्तते, बुद्ध्याः या अवस्था या स्थितिः वर्तते ततोप्यधिका उन्नता स्थितिः यस्य तत्त्वस्य अस्ति तत् तत्त्वमस्ति ब्रह्मतत्त्वम्। सुषुप्त्यावस्थायां मूर्छावस्थायाम् अपि इदं तत्त्वं प्रशान्तरूपेण एव तिष्ठति। जागृतावस्थायां तु एतत् तत्त्वं प्रशान्तरूपेण अस्त्येव, किन्तु निद्रावस्थायां सुषुप्त्यावस्थायां मूर्छावस्थायाम् अपि इदं तत्त्वं प्रशान्तमेव अस्ति। यः प्रशान्तः अस्ति सः सर्वेषु कालेषु प्रशान्तः अस्ति, सर्वासु अवस्थासु प्रशान्तः अस्ति। यथा कूर्मः कूर्मोऽङ्गानीव सर्वशः इति भगवद्गीतायाः वचनं 2 अध्यायस्य। तर्हि कूर्मः सर्वेषु कालेषु सर्वासु अवस्थासु सः कूर्मः शान्तः एव अस्ति, कदापि न युध्यति, कदापि न क्रुध्यति। एतद्वयं वैशिष्ट्यमस्ति। अस्माभिः कदापि एतद् वर्णनं न ज्ञातम्, एतद् वर्णनं पुराणेषु न पठितं। स्यात् चेत् स्यात्, किन्तु अहं न पठितवान्, न श्रुतवान्। यत् कूर्मेण केनचित् सह युद्धं कृतम् इति अहं न श्रुतवान्, पठितवान्। कारणं कूर्मः कदापि युद्धं न स्वीकरोति, न युध्यति। सर्वाण्यपि इन्द्रियाणि संयम्य शान्त्या प्रशान्ततया सः कूर्मः उपविष्टः भवति। अतः एतस्मिन् विषये यदा यदा चर्चा निर्गच्छति तदा तदा शास्त्राणि एकमेव उदाहरणं यच्छन्ति। महापुरुषाः अपि एकस्मिन् विषये एव उदाहरणपूर्वकं स्वविषयपुष्टिं कुर्वन्ति। तदुदाहरणमस्ति कूर्मस्य। तर्हि प्रशान्तम् अर्थात् अत्यन्तं शान्तिमयं तत्त्वम् अस्ति प्रशान्ततत्त्वं। ब्रह्मतत्त्वम् एतादृशम् अस्ति, एतादृशं ब्रह्मतत्त्वं वर्तते। अतः इदमपि एकं विशेषणम्। यः कोऽपि युगः भवति वा यत्किमपि युगं भवति, युगशब्द उभयलिङ्गी अस्ति, पुल्लिङ्गे अपि अस्ति युगः युगौ युगाः, नपुंसकलिङ्गे अपि अस्ति युगं युगे युगानि। अतः यत्किमपि युगमस्ति, किन्तु तस्य युगस्य ये धर्माः सन्ति तेषु धर्मेषु अयम् एकः धर्मः अत्र न स्पृशति। अयम् एकः धर्मः नाम
सर्वेषु युगेषु ब्रह्मतत्त्वं प्रशान्तम् अस्ति। सत्युगे वातावरणं बहु उत्तमं भवति, देशकाल धर्मानुगुणं सर्वम् उत्तमं तत्त्वमेव सत्युगे भवति इति कृत्वा ब्रह्मतत्त्वं सत्युगे शान्तं प्रशान्तम् अस्ति इति न, कलियुगे अपि ब्रह्मतत्त्वं प्रशान्तम् एव अस्ति इति अत्र कथनस्य बीजम्। अतः इदम् एकं विशेषणं वर्तते ब्रह्मणः, प्रशान्तम्। कदाचित् कदाचित् एतादृशी अवस्था आगच्छति, अस्माभिः अनुभूतिरपि क्रियते, ओ अद्य मनः बहु शान्तमस्ति, बुद्धिः शान्ता अस्ति, प्रकृतिः प्रशान्ता अस्ति इति कदाचित् अनुभूयते। किन्तु सा अनुभूतिः यदि क्रमेण वृद्धिं गच्छति चेदेव पुनः एतस्य विशेषतया अनुभवः भवति। अस्तु, अग्रिमं विशेषणं वर्तते आद्यन्तविहीनम् इति एकं विशेषणमस्ति। आद्यन्तविहीनम्, यस्य आदि अपि नास्ति, यस्य अन्तः अपि नास्ति, अर्थात् नित्यमस्ति, शाश्वतमस्ति, अव्ययमस्ति, अविकारी अस्ति, असीमम् अस्ति, मरणपरिच्छिन्नं तादृशम् इदं तत्त्वम्, अन्तरहितं, विकाररहितं, अपरिवर्तनशीलम् इदं तत्त्वम् अस्ति इति आद्यन्तविहीनम्। यस्य आदि नास्ति तस्य अन्तः नास्ति इति तु सामान्यतया अस्माभिः उच्यते। अनन्तः इति ईश्वरस्य एकः गुणः अस्ति, एकं विशेषणम् अस्ति, अनन्तः। अन्तः नास्ति यस्य, कस्य अन्तः नास्ति? यस्य आदिभागः नास्ति तस्य अन्तः अपि नास्ति। धन्वन्तरि संहितायाम् एकः श्लोकः अस्ति, अच्युतानन्त गोविन्द नामोच्चारण भेषजात् नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहम्। एतादृशं तत्र अस्ति एकं पद्यम्। तर्हि तत्र एकं विशेषणं परमात्मना प्रदत्तं वर्तते, अनन्तः। परमात्मा अनन्तः अस्ति, अर्थात् तस्य अन्तः नास्ति, सर्वेषु कालेषु अस्ति, सर्वासु अवस्थासु अस्ति, सर्वेषु युगेषु अस्ति। जगतः यदा उत्पत्तिः अस्ति तदानीमप्यस्ति यस्य उपस्थितिः। जगतः पालनं परमात्मा यदा करोति तस्मिन् समयेपि यत् तत्त्वं भवति तत् तत्त्वम् अस्ति, मध्यभागेपि अस्ति, अन्तभागेपि अस्ति। यदा एतस्य जगतः प्रलयः भवति, प्रलयानन्तरमपि यत् तत्त्वं स्थिरं तिष्ठति, चिरं तिष्ठति, स्थिरं तिष्ठति। अतः आद्यन्तहीनम्, आद्यन्तविहीनम् इति एकं विशेषणम् अत्र प्रतिपादितं वर्तते। आद्यन्तविहीनम्, आदि अन्तरहितम्। तर्हि इदं ब्रह्मतत्त्वम् अस्ति। अस्माकम् आविर्भावः जन्म न जातं तस्मिन् समयेपि इदं तत्त्वम् आसीत्। इदानीम् अस्माकम् उपस्थितिः भूतले अस्ति, एतस्मिन् समयेपि ब्रह्मतत्त्वस्य उपस्थितिः अस्ति। यदा वयं न भविष्यामः तदानीमपि एतस्य सत्ता भविष्यति, इदं ब्रह्मतत्त्वं भविष्यति इति कृत्वा आद्यन्तविहीनम् इति एकं विशेषणम् अत्र प्रोक्तं वर्तते भगवत्पादैः। अतः इदमपि एकम् उत्तमं विशेषणम्। अस्माभिः एतेषु विशेषणेषु बहु विचारं कृत्वा एकस्मिन्नेव विशेषणे अधिकः कालः यापनीयः चेत् निधिध्यासनमपि आगमिष्यति, ब्रह्मतत्त्वस्य परिचयोऽपि भविष्यति, एवं च ब्रह्मणः किं स्वरूपं तदपि वयं ज्ञास्यामः। अग्रिमं विशेषणमस्ति अक्रियम्। महत्वपूर्णम् इदं विशेषणमस्ति, अक्रियम्। भवतु, सर्वाण्यपि विशेषणानि महत्वपूर्णानि सन्ति, किन्तु अत्र उक्तमस्ति अक्रियम्, क्रियारहितम्। प्रकृतिः क्रियां करोति, परब्रह्मणा क्रिया न क्रियते। परब्रह्म तत्त्वं क्रियां न करोति, परब्रह्म तत्त्वेन क्रिया न क्रियते। अक्रियं, क्रियारहितम् इदं तत्त्वमस्ति। सर्वं कृत्वापि किमपि न करोति। विरोधत्वम् अत्र दृश्यते। सर्वं करोति तथापि किमपि न करोति। अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न च क्रियः। श्रीमद्भगवद्गीतायां 6ष्ठोऽध्यायः प्रथमः श्लोकः। तत्र एतस्य विशेषतया स्पष्टता कृता वर्तते। यदि तस्य श्लोकस्य अनुसन्धानं क्रियते चेत् सर्वं कृत्वापि किमपि न करोति। कारणं फलाकांक्षा नास्ति, कर्तव्य कर्म पालनम् अस्ति, तदर्थं काचित् क्रिया अस्ति चेत् कृत्वापि अक्रिया।
फलासक्तः न भवति, फलेन बद्धः न भवति, फलस्पृहायाम् एव कर्म प्रवृत्तिः न भवति, तथापि स्वकर्म करोति, स्वकर्तव्य पालनं कृत्वा करोति। इदं मम दायित्वमस्ति, इदं मम कर्तव्यमस्ति, अतः अहं निरपेक्ष भावेन इदं कर्म करोमि चेत् परमात्मा तथा अस्ति। प्रकृतिं सृजति किन्तु प्रकृतौ लीनः न भवति इति कृत्वा अक्रियः। अत्र नपुंसकलिङ्गे विशेष्यपदमस्ति इति कृत्वा अक्रियम्। नान्यथा ईश्वरः अक्रियः, सन्न्यासी अक्रियः। सन्न्यासी अक्रियः, सन्न्यासी शब्दः पुल्लिङ्गे अस्ति किन्तु इन्नन्त शब्दः अस्ति, सन्न्यासिन् शब्दः अस्ति। तर्हि अक्रियः, क्रियारहितः, नास्ति क्रिया यस्मिन्, सर्वं कृत्वापि किमपि न करोति, सर्वं करोति किमपि न करोति। या प्रकृतिः सर्वं करोति तां प्रकृतिं सृजति, पश्चात् सर्वं सा प्रकृतिः करोति। तद्वद् अस्माकमपि एतादृशी एका स्थितिः आगच्छति, कालक्रमेण आगच्छति, किन्तु यदि अस्माकं तत्र स्थैर्यम् अस्ति चेदेव इयं स्थितिः आगच्छति। इयम् उत्तमा एका स्थितिः वर्तते, एका अवस्था, एका दशा एव आभ्यन्तरजगति तादृशी भवति, यदा तस्मिन् समये सा क्रिया भवति, किन्तु वयं यदि ध्यानेन स्वात्मदर्शनं कुर्मः चेत् तदपि ज्ञातुं शक्नुमः यद् काचित् क्रिया केनचित् कारणेन भवति, किन्तु अहं तु अत्र साक्षिभावेन सर्वं पश्यामि, उदासीनतया अहम् अत्र उपविष्टः अस्मि, किन्तु सर्वं पश्यामि, भवति। यस्मिन् समये यत् कर्तव्यमस्ति तद् भवति। स्नानावसरे स्नानं भवति, सन्ध्यावसरे सन्ध्या भवति, साधनावसरे साधना भवति, पाठनावसरे पाठनं भवति। एतत् सर्वं भवति, न तु क्रियते, न करोमि, अपि तु भवति। एवं च कश्चित् साक्षिभावेन पश्यति। इयम् अवस्था या वर्तते सा अक्रिया। यदा अहं सन्ध्यां करोमि तदानीमपि अहं पश्यामि यत् कश्चित् सन्ध्यां करोति, अहं पश्यामि। यदा स्वात्मदर्शनं करोमि चेत् भावः भवति सन्ध्या भवति, अहं न करोमि। यथा सत्रावसरे आभ्यन्तर जगति कश्चित् स्थितः अस्ति, सः वादयति, अहं न वदामि। तद्वद् यदि भवन्तः सावधानतया एकाग्रतया यदि भवन्तः शृण्वन्ति चेदपि भवन्तः वक्तुं प्रभवन्ति, कश्चित् श्रावयति, अहं न शृणोमि। एतादृशी अवस्था आगच्छति। कश्चित् श्रावयति, अहं तु प्रशान्ततया उपविष्टः अस्मि। इयम् एका साहजिकी क्रिया अस्ति, सा क्रिया भवति। कश्चित् आभ्यन्तरजगति स्थितः ईश्वरः श्रावयति, तेन कारणेन अहं शृणोमि। नान्यथा कर्णौ भवतः, किन्तु यदि श्रोतृत्वं शक्तिः नास्ति चेत् इति कृत्वा कश्चित् श्रावयति। श्रवणेन्द्रियम् अस्ति, कर्णः अस्ति इति कृत्वा शृणोमि इति न, किन्तु एतस्मिन् कर्णे एकं श्रवणेन्द्रियम् अस्ति, तेन श्रवणेन्द्रियेण अहं शृणोमि। तदहं न शृणोमि, कश्चित् श्रावयति। अहं न वदामि, कश्चित् वादयति। अहं न पाठयामि, कश्चित् पाठयति। तद्वत् प्रेरकः कश्चित् अस्ति। संस्कृत भाषायाम् एतदर्थम् एकः शब्दः अस्ति णिजन्त प्रयोगः। एतस्य प्रयोगस्य नाम वर्तते णिजन्त प्रयोगः। सरलतया यदि वक्तव्यमस्ति चेत् प्रेरकरूपम्। दशमगणः यः अस्ति, भवाद्यादि जुहोत्यादि दिवादि स्वादिरेव च तुदादिश्च रुधादिश्च तनुक्रियादि चुरादयः। तर्हि तत्र अन्तिमः यः चुरादिगणः अस्ति, तस्य गणस्य अत्र विशेषतया आवश्यकता भवति चेदेव णिजन्तरूपं ज्ञातुं प्रभवामः, प्रेरकरूपं ज्ञातुं प्रभवामः। तर्हि अत्र परब्रह्मणः एकं विशेषणं प्रोक्तं वर्तते, अक्रियम्। सर्वव्यापकम् इदं तत्त्वम् अस्ति, सर्वं कृत्वापि किमपि न करोति। कदाचित् प्रश्नः भवति, इदं विशेषणं बहु क्लिष्टं जटिलं च वर्तते, ज्ञातुं न शक्यते। सर्वं करोति तथापि किमपि न करोति। सर्वं भुक्तं तथापि वदति अहं किमपि न भुक्तवान्। तद्वत् कया रीत्या एतत् शक्यम्? शक्यमेव नास्ति। भीमः यदि तथा वदेत्, सर्वं भुनक्ति। अन्येषां पाण्डवानां यदवशिष्टं भोजनमासीत् तदपि भीमेन भुक्तं, कारणं भीमस्य क्षुत् तादृशी आसीत् इति कृत्वा भीमेन सर्वं भुक्तं। सर्वं भुक्त्वा सः वदति अहं किमपि न भुक्तवान्, मया किमपि न भुक्तम्। कीदृशी इयम् अवस्था?
एतस्याः अवस्थायाः ज्ञानं भवति चेदेव इमाम् अवस्थामपि ज्ञातुं प्रभवामः। अत्रापि एकं विशेषणं प्रोक्तं वर्तते यद् अक्रियम्। सर्वं कृत्वापि किमपि न करोति। कारणं कर्मफले स्पृहा नास्ति, कर्मफले आसक्तिः नास्ति। तत्र निर्लेपत्वं वर्तते, जलकमलवत् स्थितिः अस्ति। पङ्के स्थित्वापि कर्दमे स्थित्वापि तत्पद्मं मलरहितम् अस्ति। तद्वत् एतस्मिन् जगति एतस्य जगतः निर्माणं येन कृतं तथापि एतस्मिन् जगति यत् तत्त्वं लिप्तं नास्ति तत् तत्त्वम् अस्ति अक्रियम्। सर्वं कृत्वापि कश्चित् परोपकारी भवति चेत् किं करोति? परोपकारं कृत्वापि सः कथयति मया परोपकारः न कृतः, परमात्मनः इयं लीला अस्ति, परमात्मना कृतमस्ति, अहं कः, निमित्तमात्रमपि अहं नास्मि इति तादृशः तत्र निर्मलभावः आगच्छति। अक्रियः इति तादृशः एकः शब्दः वर्तते। एतस्य शब्दस्यापि काचित् विशिष्टा चर्चा कालक्रमेण भवेत् चेत् भगवत्याः पराम्बायाः एकः अनुग्रहः भविष्यति। नवरात्रकालः अस्ति इति कृत्वा एतस्मिन् विषये अस्माभिः चिन्तनं कर्तव्यम्। द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः भगवच्चरणयोः समर्प्यते, कारणं कालावधिः। धर्मस्य विजयो भूयादधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ